ब्रह्म वैवर्त पुराणं प्रकृते कंडः एकपञ्चाशत्तमोऽध्यायः राधोपाख्याने कर्म विपाकः पार्वती उवाच केमोचर्ब्राह्मणं ब्रह्मन् ब्राह्मणा ब्रह्मणः सुताः नीते ज्ञानीति वचनं तन्मां व्याख्यातुमर्हसि महादेव उवाच संतोष्यतं ब्राह्मणं च स्तवेन विनयेन च क्रमेण वक्तुमारेभे मुनिसंघो वरानने सनत्कुमार उवाच त्वत्पश्चादागता लक्ष्मीः कीर्तिः सत्वं यशस्तथा सुशीला च महैश्वर्यं पितरोऽग्निसुरास्तथा आगता नृपगेहेभ्यः कृत्वा भ्रष्टश्रियं नृपं भवतुष्टो द्विजश्रेष्ठ चाशुतोषश्च वाडवः ब्राह्मणानां तु हृदयं कोमलं नवनीतवत् शुद्धं सुनिर्मलं चैव मार्जितं तपसा मुने क्षमस्वागच्छ विप्रेन्द्र शुद्धं कुरु नृपालयम् आशिषं कुरु तस्मै त्वं पवित्रपदरेणुना भृगुरुवाच अतिथिर्यस्य भग्नाशो गृहात् प्रति निवर्तते पितरस्तस्य देवाश्च वह्निश्चैव तथैव च निराशा प्रति गच्छन्ति चातिथेर प्रतिग्रहात् क्षमस्वागच्छ विप्रेन्द्र शुद्धं कुरु नृपालयम् स्त्रीघ्नैर्गोघ्नैः कृतघ्नैश्च ब्रह्मघ्नैर्गुरुतल्पगैः तुल्यदोषो भवत्येतैर्यस्यातिथिरनर्चितः पुलस्त्य उवाच पश्यन्ति ये वक्रदृष्ट्या चाचितिं गृहमागतं दत्त्वा स्वपापं तस्मै तत् पुण्यमादाय गच्छति क्षमस्व नृपदोषं च गच्छ वत्स यथा सुखम् राजा स्वकर्मदोषेन नोतस्थौ तत्क्षमां कुरु पुलह उवाच राजश्रिया विद्यया वा ब्राह्मणं यो वमन्यते विप्रस्त्रिसन्ध्यहीनो यः श्रीः नक्षत्रियो भवेत् एकादशी विहीनश्च विष्णुनैवेद्यवञ्चितः क्षमस्वागच्छ विप्रेन्द्र शुद्धं कुरु नृपालयम् ऋतुरुवाच ब्राह्मणः क्षत्रियो वापि वैश्यो वा शूद्र एव च दीक्षाहीनो भवेत् सोऽपि ब्राह्मणं यो वमन्यते धनहीन पुत्रहीनो भार्याहीनो भवेद्ध्रुवम्
क्षमस्वागच्छ भगवन् शुद्धं कुरु नृपालयम्। अङ्गिरा उवाच, ज्ञानवान् ब्राह्मणो भूत्वा ब्राह्मणं यो वमन्यते वृषवाहो भवेत् सोऽपि भारते सप्त जन्मसु। मरीचिरुवाच, पुण्यक्षेत्रे भारते च देवं च ब्राह्मणं गुरुं विष्णुभक्तिविहीनश्च स भवेत्यो वमन्यते। कश्यप उवाच, वैष्णवं ब्राह्मणं दृष्ट्वा यो ह सत्यवमन्यते विष्णुमन्त्रविहीनश्च तत्पूजाविरतो भवे। प्रचेता उवाच, अतिथिं ब्राह्मणं दृष्ट्वा नाभ्युत्थानं करोति यः पितृमात्रो भक्तिहीनः स भवेद् भारते भुवि प्राप्नोति कौञ्जरीं योनिं सम्मोढसप्तजन्मसु शीघ्रं गच्छ द्विजश्रेष्ठ राज्ञे देह्याशिषशुभाः। दुर्वासा उवाच, गुरुं वा ब्राह्मणं वापि देवता प्रतिमामपि दृष्ट्वा शीघ्रं न प्रणमेत् स भवेत् सुकरो भुवि। मिथ्या साक्षी च भवति तथा विश्वासघातकः क्षमस्व सर्वमस्माकम् आतिथ्यग्रहणं कुरु। राजोवाच, छलेन कथितो धर्मो युष्माभिर्मुनिपुङ्गवैः सर्वं कृत्वा च विस्पष्टं मां मूढं बोधयन्त्वहो। स्त्रीघ्नगोघ्नकृतज्ञानां गुरुस्त्रीगामिनां तथा ब्रह्मज्ञानां च को दोषो ब्रूत मां योगिनां वराः। वसिष्ठ उवाच, कामतो गोवधे राजन् वर्षं तीर्थं भ्रमिन्नरः यवयावकभोजी च करेण च जलं पिबेत्। तदा धेनो शतं दिव्यं ब्राह्मणेभ्यः सदक्षिणं दत्त्वा मुञ्चति पापा च भोजयित्वा शतं द्विजान्। प्रायश्चित्ते तु वैचीर्णे सर्वपापान्न मुच्यते पापावशेषाद् भवति दुःखे चाण्डाल एव च। आतिदेशिकहत्यायां तदधं फलमश्नुते प्रायश्चित्तानुकल्पेन सर्वपापान्न मुच्यते। शुक्र उवाच, मोहत्यात् विगुणं पापं स्त्रीहत्यायां भवेद्ध्रुवम् षष्टिवर्षसहस्राणि कालसूत्रे वसेद्ध्रुवम्। ततो भवेन्महापापी सुकरसप्तजन्मसु ततो भवति सर्पश्च सप्तजन्मन्यतः शुचिः। बृहस्पतिरुवाच,
स्त्रीहत्या द्विगुणं पापं ब्रह्महत्या कृतो भवेत् लक्षवर्षं महाघोरे कुम्भे पाके वसे ध्रुवं ततो भवेन्महापापे विष्टाकेटशताब्दकम् ततो भवते सर्पश्च सप्तजन्मन्यतः शुचिः। गौतम उवाच दोषकृतग्ने राजेन्द्र ब्रह्महत्या चतुर्गुणः निष्कृतेर्नास्ति वेदोक्ता कृतज्ञानां च निश्चितम्। राजोवाच लक्षणं च कृतज्ञानां वद वेद विदाम्बर कृतज्ञकतिधा प्रोक्तः केषु को दोष एव च। ऋष्यशृङ्ग उवाच कृतज्ञा षोडशविधाः सामवेदे निरूपिताः सर्वप्रत्येकदोषेण प्रत्येकं फलमश्नुते कृते सत्ये च पुण्ये च स्वधर्मे तपसि स्थिते प्रतिज्ञायां च दाने च स्वगोष्ठे परिपालने गुरुकृत्ये देवकृत्ये काम्यकृत्ये द्विजार्चने नित्यकृत्ये च विश्वासे परधर्मप्रधानयोः एतान्यो हन्ति पापिष्टः सकृतज्ञ इति स्मृतः। एतेषां सन्ति लोकाश्च तज्जन्म भिन्नयोनिषु यान्यांश्च नरकांस्ते च यान्ति राजेन्द्रपापिनः। ते च नरका सन्ति यमलोके सुनिश्चितम्। सुयज्ञ उवाच के किं कृत्वा कृतज्ञाश्च कान् कान् गच्छन्ति रौरवान् प्रत्येकं श्रोतुमिच्छामि वक्तुमर्हसि मे प्रभो। कात्यायन उवाच कृत्वा शपथरूपं च सत्यं हन्ति न पालयेत् सकृतज्ञकालसूत्रे वसे देव चतुर्युगम् सप्तजन्मसु काकश्च सप्तजन्मसु पेचकः तत शूद्रो महाव्याधिः सप्तजन्मस्वतशुचिः। सनन्दन उवाच पुण्यं कृत्वा वदत्येव कीर्तिवर्धनहेतुना सकृतज्ञस्तप्तसूर्म्यां वसत्येव युगत्रयम् पञ्चजन्मसु मण्डूकस्त्रिषि जन्मसु कर्कटः तदा मूको महाव्याधिर्दरिद्रश्च ततः शुचिः। सनातन उवाच स्वधर्मं हन्ति यो विप्रः सन्ध्यात्रय विवर्जितः अतर्पयंश्च यत्स्नाति विष्णो नैवेद्यवर्जितः विष्णुपूजा विष्णुभक्ति विष्णुमन्त्रविहीनकः एकादशी विहीनश्रीकृष्णजन्मदिने तथा
शिवरात्रौ च यो भुङ्क्ते श्रीरामनवमी दिने पितृकृत्यादिहीनो यः सकृतज्ञ इति स्मृतः कुम्भे पाके वसत्येव यावदिन्द्राश्चतुर्दश ततश्चाण्डालतां याति सप्तजन्मसु निश्चितम् शतजन्मणि गृध्रश्च शतजन्मणि सूकरः ततो भवेद्ब्राह्मणश्च शूद्राणां सोपकारकः ततो भवेज्जन्म सप्त ब्राह्मणो वृषवाहकः शूद्राणां शवदाही च भवेत् सप्तसु जन्मसु द्विजो भूत्वा सप्तजनो भारते वृषलीपतिः भुक्त्वा स्वभोगलेशं च भ्रमित्वा याति रौरवम् पुनःपुनः पापयोनिं नरकं च पुनःपुनः ततो भवेद्गर्धभश्च मार्जर पञ्चजन्मसु पञ्चजन्मसु मण्डुको निच्छुद्धस्तत क्रमात् सुयज्ञवाच शूद्राणां सोपकरणे शूद्राणां शवदाहने शूद्रान्न भोजने वापि शूद्रस्त्रे गमनेऽपि च ब्राह्मणानां च को दोषो वृषाणां वाहने तथा एतान् सर्वान् समालोच्य ब्रूहि मां निश्चितं मुने पराशर उवाच शूद्राणां सोपकारश्च यो विप्रो ज्ञान् दुर्बलः असि पत्रे वसत्येव युगानामेकसप्ततिः ततो भवेद्गर्धभश्च मूषकसप्तजन्मसु तैलकेटसप्तजन्म स्वतशुद्धो भवेन्नरः जरत्कारुरुवाच भृत्यद्वारा स्वयं वापि यो विप्रो वृषवाहकः सकृतज्ञ इति ख्यातः प्रसिद्धो भारते नृप ब्रह्महत्या समं पापं तन्नित्यं वृषताडने वृषपृष्ठे भारदानात् पापं तद्विगुणं भवेत् सूर्यातपे वाहयेद्यः शुधितं तृषितं वृषम् ब्रह्महत्या शतं पापं लभते नात्र संशयः अन्नं विष्ठा जलं मूत्रं विप्राणां वृषवाहिनां पितरो नैव गृह्णन्ति तेषां श्राद्धं च तर्पणं देवता न हि गृह्णन्ति तेषां पुष्पं फलं जलं ददाति यदि दम्भेन विपाताय प्रकल्पते यो भुङ्क्ते कामतोन्नं च ब्राह्मणो वृषवाहिनां नाधिकारो भवेत् तेषां पितृदेवार्चने नृप लालाकुण्डे वसत्येव यावच्चन्द्रदिवाकरौ
निष्ठा भक्ष्यं मूत्रजलं तत्र तस्य भवेद्ध्रुवं त्रिंसन्ध्यं ताडयेत्तं च त्रिसन्ध्यं ताडयेत्तं च शूलेन यमकिङ्करः उल्कां ददाति मुखतः सूच्याक्रन्तते सन्ततम् षष्टिवर्षसहस्राणि विष्ठायां च कृमिर्भवेत् ततः काकपञ्चजन्म स्वथैवम्बक एव च पञ्चजन्मसु गृध्रश्च शृगालसप्तजन्मसु ततो दरिद्रशूद्रश्च महाव्याधिस्ततः शुचिः भरद्वाज उवाच शूद्राणां शवदाहीयः सकृतघ्न इति स्मृतः वयप्रमाणा राजेन्द्र ब्रह्महत्यां लभे ध्रुवं तत्तुल्ययोनि भ्रमणा तत्तुल्यनरकाच्युचिः यो दोषो ब्राह्मणानां च शूद्राणां शवदाहने तावदेव भवेद्दोषः शूद्रश्राद्धान्न भोजने विभाण्डक उवाच पितृश्राद्धे च शूद्राणां भुङ्क्ते यो ब्राह्मणो धमः सुरापीतो ब्रह्मघाते पितृदेवार्चनाद् बहिः मार्कण्डेय उवाच यो दोषो ब्राह्मणानां च शूद्रस्त्रे गमने नृप अहं वक्ष्यामि वेदोक्तं सावधानं निशामय कृतज्ञानां प्रधानश्च यो विप्रो वृषलीपतिः कृमिदं श्रेवसेत्सोऽपि यावदिन्द्राश्चतुर्दश क्रमे भक्ष्यो भवेत् विप्रो विद्धश्च यमकिङ्करैः प्रतिमायां तप्तलौह्याम् आश्लेषयति नित्यशः ततश्च पुंश्चलीयो नो क्रमिर्भवति निश्चितम् एवं वर्षसहस्रं च ततः शूद्रस्ततः शुचिः सुयज्ञ उवाच अन्येषां च कृतज्ञानां वद कर्म फलं मुने श्लाघ्यो मे ब्रह्मशापश्च कस्य सम्पद्विनापदम् धन्योऽहं कृतकृत्योऽहं सफलं जीवनं मम आगतास्तु यतो मुक्ता मद्गेहे मुनयसुराः इति श्रीब्रह्मवैवर्तमहापुराणे प्रकृते खण्डे नारद नारायणसंवादे नृपमुनिसंवादे राधोपाख्याने कर्मविपाको नामैकपञ्चाशत्तमोऽध्यायः।